श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः पायाद्दिगम्बरो गुह्यं नु हरिः पातु मे कटिं नाभिं पातु जगत्त्रष्टोधरं पातु दलोदरः कृपाळुः पातु हृदयं षड्भुजः पातु मे भुजौ स्रक्कुण्डीशूलडमरुशङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखं जिह्वा मे वेदवाक् पातु नेत्र मे पातु दिव्यदृक् नासिकां पातु गन्धात्मा पातु पुण्यश्रवाः श्रुती ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पातीस्वः पातु ज्ञानेन्द्रियाण्यजः सर्वान्तरोऽन्तःकरणं प्राणान्मे पातु योगिराट् उपरिष्टददात्ताच्छः पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जतं कवचेनान्यात् स्थानमे दिव्यदर्शनः राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः आदिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु धनधान्यगृहक्षेत्र श्रीपुत्रपशुकिङ्करान् ज्ञातीञ्च पातु मे नित्यमनसूयानन्दवर्धनः बालोन्मत्तपिशाचाभो द्युन्यट्सन्धिषि पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः एतत्तत्तकवचं सन्नह्यात् भक्तिभावितः सर्व अनर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सः देहान्ते तत्पदं व्रजेत् इति श्रीवासुदेवानन्दसरस्वती विरचितं श्रीदत्तात्रेयकवचम्।